श्री परमात्मने नमः। अथ प्रथमोऽध्यायः। अथातो रसविमानं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। इह खलु व्याधीनां निमित्तपूर्वरूप रूपोपशय संख्या प्राधान्य विधि विकल्प बल काल विशेषाननुप्रविश्यानन्तरं दोष भेषज देश काल बल शरीर साराहार सात्म्य सत्व प्रकृति वयसां मानमवहितमनसा यथावज्ञेयं भवति भिषजा। दोषादिमानज्ञानाय तत्त्वात् क्रियायाः न हि अमानज्ञो दोषादीनां भिषक् व्याधि निग्रह समर्थो भवति। तस्मात् दोषादिमानज्ञानार्थं विमानस्थानम् उपदेक्ष्यामोऽग्निवेश। तत्रादौ रसद्रव्यदोषविकारप्रभावान् वक्ष्यामः। रसास्तावत् षट् मधुराम्ल लवण कटुतिक्त कषायाः ते सम्यक् उपयुज्यमानाः शरीरं यापयन्ति। मिथ्योपयुज्यमानास्तु खलु दोषप्रकोपाय उपकल्पन्ते। दोषाः पुनस्त्रयः वात पित्त श्लेष्माणः। ते प्रकृतिभूताः शरीरोपकारका भवन्ति। विक्रेतिम् आपन्नास्तु खलु नानाविधैः विकारैः शरीरम् उपतापयन्ति। तत्र दोषम् एकैकं त्रयस्त्रयो रसा जनयन्ति त्रयस्त्रयश्चोपशमयन्ति। तद्यथा कटुतिक्तकषाया वातं जनयन्ति मधुराम्ल लवणास्त्वेनं शमयन्ति। कट्वम्ललवणाः पित्तं जनयन्ति मधुरतिक्तकषायास्त्वेन क्षमयन्ति। मधुराम्ललवणाः श्लेष्माणं जनयन्ति कटुतिक्तकषायास्त्वेनं शमयन्ति। रसदोषसन्निपाते तु ये रसा यैः दोषैः समानगुणाः समानगुणभूयिष्ठा वा भवन्ति ते तान् अभिवर्धयन्ति। विपरीतगुणा विपरीतगुणभूयिष्ठा वा शमयन्ति अभ्यस्यमाना इति। एतद्व्यवस्था हेतोः षट्त्वम् उपदिश्यते रसानां परस्परेण संश्रेष्टानां त्रित्वं च दोषाणां संसर्गविकल्पविस्तरो येषाम् अपरिसङ्ख्येयो भवति विकल्पभेदा परिसङ्ख्येयत्वात्। तत्र खलु अनेकरसेषु द्रव्येषु अनेकदोषात्मकेषु च विकारेषु रसदोषप्रभावम् एकैकस्येनाभिसमीक्ष्य ततो द्रव्यविकारयोः प्रभावतत्त्वं व्यवस्येत्। न तु एवं खलु सर्वत्र। न हि विक्रेति विषमसमवेतानां नानात्मकानां परस्परेण चोपहतानाम् अन्यैश्च विकल्पनैर्विकल्पितानाम् अवयवप्रभावानुमानेनैव समुदायप्रभावतत्त्वम् अध्यवसातुं शक्यम्। तथा युक्ते हि समुदये समुदायप्रभावतत्त्वम् एवम् एवोपलभ्य ततो द्रव्यविकारप्रभावतत्त्वं व्यवस्येत्। तस्माद् रसप्रभावतश्च द्रव्यप्रभावतश्च दोषप्रभावतश्च विकारप्रभावतश्च तत्त्वम् उपदेक्ष्यामः। तत्रैष
रसप्रभाव उपदिष्टो भवति। द्रव्यप्रभावं पुनरुपदेक्ष्यामः। तैल सर्पिर्मधुनि वातपित्तश्लेष्म प्रशमनार्थानि द्रव्याणि भवन्ति। तत्र तैलं स्नेहोष्ण्यगौरवोपपन्नत्वात् वातं जयति सततम् अभ्यस्यमानम्। वातो हि रोक्ष सेत्य लाघवोपपन्नो विरुद्धगुणो भवति। विरुद्धगुणसन्निपाते हि भूयसाल्पम् अवजीयते। तस्मात् तैलं वातं जयति सततम् अभ्यस्यमानम्। सर्पिः खलु एवम् एव पित्तं जयति। माधुर्याच्छेत्यान्मन्दत्वाच्च पित्तं हि अमधुरम् उष्णं तीक्ष्णं च। मधु च श्लेष्माणं जयति। रोक्ष्यात्तेक्ष्ण्यात् कषायत्वाच्च श्लेष्मा हि स्निग्धो मन्दो मधुरश्च। यच्चान्यत् अपि किञ्चित् द्रव्यम् एवं वातपित्तकफेभ्यो गुणतो विपरीतं स्यात् तच्च एताञ्जयति अभ्यस्यमानम्। अथ खलु त्रीणि द्रव्याणि नात्युपयुञ्जिताधिकम् अन्येभ्यो द्रव्येभ्यः। तद्यथा पिप्पली क्षारः लवणम् इति। पिप्पल्यो हि कटुकाः सत्यो मधुरविपाका गुर्व्यो नात्यर्थं स्निग्धोष्णाः। प्रक्लेदिन्यो भेषजाभिमताश्चताः सद्यः शुभाशुभकारिण्यो भवन्ति। आपातभद्राः प्रयोग समसाद्गुण्यात् दोषसञ्चयानुबन्धाः। सततम् उपयुज्यमाना हि गुरुप्रक्लेदित्वात् श्लेष्माणम् उत्क्लेशयन्ति। औष्ण्यात् पित्तं न च वातप्रशमनायोपकल्पन्तेऽल्पस्नेहोष्णभावात्। योगवाहिन्यस्तु खलु भवन्ति। तस्मात् पिप्पलिर्नात्युपयुञ्जीत। क्षारः पुनः रोष्ण्यतेक्ष्णय लाघवोपपन्नः क्लेदयत्यादौ पश्चाद्विशोषयति। स पचन दहन भेदनार्थम् उपयुज्यते। सोऽति प्रयुज्यमानः केशाक्षी हृदय पुंस्त्वोपघातकरः सम्पद्यते। ये हि एनं ग्रामनगरनिगमजनपदाः सततम् उपयुञ्जते। त आन्ध्य शाण्ड्य खालित्य पालित्य भाजो हृदयापकर्तिनश्च भवन्ति। तद्यथा प्राच्यास्तीनाश्च। तस्मात् क्षारं नात्युपयुञ्जीत। लवणं पुनः औष्ण्यतेक्ष्ण्योपपन्नम् अनतिगुरु अनतिस्निग्धम् उपक्लेदि विस्रंसनसमर्थम् अन्नद्रव्य रुचिकरम् आपातभद्रं प्रयोगसमसाद्गुण्यात् दोषसञ्चयानुबन्धम् तद्रोचनपाचनोपक्लेद विस्रंसनार्थम् उपयुज्यते। तदत्यर्थम् उपयुज्यमानं ग्लानिशैथिल्यदौर्बल्याभिनिवृत्तिकरं शरीरस्य भवति। ये हि एनत् ग्रामनगरनिगमजनपदाः सततम् उपयुञ्जते। ते भूयिष्ठं ग्लास्नवः शिथिलमांसशोणिता अपरिक्लेशसहाश्च भवन्ति। तद्यथा बाहलीक सौराष्ट्रिक सैन्धव सौवीरकाः ते हि पयसापि
सह लवणम् अश्नन्ति येऽपीह भूमे रत्युषरा देशास्तेषु औषधिविरुद्वनस्पति वानस्पत्या न जायन्ते अल्पतेजसो वा भवन्ति लवणोपहतत्वात् तस्मात् लवणं नात्युपयुञ्जीत ये हि अतिलवणसात्म्याः पुरुषास्तेषाम् अपि खालित्यपालित्यानि वलयश्चाकाले भवन्ति तस्मात् तेषां तत्सात्म्यतः क्रमेणापगमनं श्रेयः सात्म्यम् अपि क्रमेण उपनिवर्त्यमानम् अदोषम् अल्पदोषं वा भवति सात्म्यं नाम तत् यत् आत्मनि उपशेते सात्म्यार्थो हि उपशयार्थः तत्त्रिविधं प्रवरावरमध्यविभागेन सप्तविधं तु रसैकैकत्वेन सर्वरसोपयोगाच्च तत्र सर्वरसं प्रवरम् अवरम् एकरसं मध्यं तु प्रवरावरमध्यस्थम् तत्रावरमध्याभ्यां सात्म्याभ्यां क्रमेणैव प्रवरम् उपपादयेत् सात्म्यं सर्वरसम् अपि च सात्म्यम् उपपन्नः प्रकृत्यादि उपयोक्त्रष्टमानि सर्वाणि आहारविधिविशेषायतनानि अभिसमीक्ष्य ईतम् एवानुरुध्येत तत्र खलु इमानि अष्टौ आहारविधिविशेषायतनानि भवन्ति तद्यथा प्रकृतिकरणसंयोगराशिदेशकालोपयोग संस्थोपयोक्त्रष्टमानि भवन्ति तत्र प्रकृतिः उच्यते स्वभावो यः स पुनः आहारौषधद्रव्याणां स्वाभाविको गुर्वादिगुणयोगः तद्यथा माश मुद्गयोः शुकरैणयोश्च करणं पुनः स्वाभिकानां द्रव्याणाम् अभिसंस्कारः संस्कारो हि गुणान्तराधानम् उच्यते ते गुणास्तोयाग्नि सन्निकर्ष शौचमन्थन देशकालवासन भावनादिभिः कालप्रकर्षभाजनादिभिश्चाधीयन्ते संयोगः पुनर्द्वयोः बहुनां वा द्रव्याणां संहति भावः सविशेषम् आरभते यं पुनः नैकैकशो द्रव्याण्यारभन्ते तद्यथा मधुसर्पिषोः मधुमत्स्यपयसां च संयोगः राशिस्तु सर्वग्रह परिग्रहो मात्रामात्रफलविनिश्चयार्थः तत्र सर्वस्याहारस्य प्रमाणग्रहणम् एकपिण्डेन सर्वग्रहः परिग्रहः पुनः प्रमाणग्रहणम् एकैकस्येनाहारद्रव्याणाम् सर्वस्य हि ग्रहः सर्वग्रहः सर्वतश्च ग्रहः परिग्रह उच्यते देशः पुनः स्थानं सद्रव्याणाम् उत्पत्तिप्रचारो देशसात्म्यं चाचष्टे कालो हि नित्यगश्चावस्थिकश्च तत्रावस्थिको विकारम् अपेक्षते नित्यगस्तु ऋतुसात्म्यापेक्षः उपयोगसंस्था तु उपयोगनियमः स जीर्णलक्षणापेक्षः उपयोक्ता पुनः यस्तम् आहारम् उपयुङ्क्ते यदा यत्तम् ओकसात्म्यम् इति
अष्टौ आहारविधि विशेषायतनानि व्याख्यातानि भवन्ति। येषां विशेषाः शुभाशुभफलाः परस्परोपकारका भवन्ति तान् बुभुत्सेत। बुद्ध्वा च हितेप्सुः एव स्यात् न च मोहात् प्रमादाद्वा प्रियम् अहितम् असुखोदर्कम् उपसेव्यम् आहारजातम् अन्यद्वा किञ्चित्। तत्र इदम् आहारविधिविधानम् अरोगाणाम् आतुराणां चापि केषाञ्चित् काले प्रकृत्यैव हिततमं भुञ्जानानां भवति। उष्णं स्निग्धं मात्रावत् जीर्णे वीर्याविरुद्धम् इष्टे देशे इष्टसर्वोपकरणं नातिद्रुतं नातिविलम्बितम् अजल्पन् अहसन् तन्मना भुञ्जीत आत्मानम् अभिसमीक्ष्य सम्यक्। तस्य साद्गुण्यम् उपदेक्ष्यामः। उष्णम् अश्नीयात्। उष्णं हि भुज्यमानं स्वदते। भुक्तं च अग्निम् औदर्यम् उदीरयति। क्षिप्रं जरां गच्छति। वातम् अनुलोमयति। श्लेष्माणं च परिह्रासयति। तस्मात् उष्णम् अश्नीयात्। स्निग्धम् अश्नीयात्। स्निग्धं हि भुज्यमानं स्वदते। भुक्तं च अनुदीर्णम् अग्निम् उदीरयति। क्षिप्रं जरा गच्छति। वातम् अनुलोमयति। शरीरम् उपचिनोति। दृढीकरोतीन्द्रियाणि। बलाभिवृद्धिम् उपजनयति। वर्णप्रसादं चाभिनिर्वर्तयति। तस्मात् स्निग्धम् अश्नीयात्। मात्रावत् अश्नीयात्। मात्रावद्धि भुक्तं वातपित्तकफानपीडयत् आयुः एव विवर्धयति केवलम्। सुखं गुदमनुपर्येति। न चोष्माणम् उपहन्ति। अव्यथं च परिपाकमेति। तस्मान्मात्रावत् अश्नीयात्। जीर्णे स्नीयात्। अजीर्णे हि भुञ्जानस्याभ्यवहृतम् आहारजातं पूर्वस्याहारस्य रसमपरिणतम् उत्तरेणाहाररसेनोपसृजत् सर्वान् दोषान् प्रकोपयत्याशु। जीर्णे तु भुञ्जानस्य स्वस्थानस्थेषु दोषेषु अग्नौ चोदीर्णे जातायां च बुभुक्षायां विव्रेतेषु च स्रोतसां मुखेषु विशुद्धे चोद्गारे हृदये विशुद्धे वातानुलोम्ये विश्रेष्टेषु च वातमूत्रपूरीशवेगेषु अभ्यवहृतम् आहारजातं सर्वशरीरधातून् अप्रदूषयद् आयुः एवाभिवर्धयति केवलम्। तस्मात् जीर्णे स्नीयात्। वीर्याविरुद्धम् अश्नीयात्। अविरुद्धवीर्यम् आश्नन् हि विरुद्धवीर्याहारजैः विकारैः नोपसृज्यते। तस्मात् वीर्याविरुद्धम् अश्नीयात्। इष्टे देशे इष्टसर्वोपकरणं चाश्नीयात्। इष्टे हि देशे भुञ्जानो नानिष्टदेशजै मनोविघातकरै भावै मनोविघातं प्राप्नोति। तथैवेष्टैः सर्वोपकरणैः। तस्मात् इष्टे देशे तथेष्टसर्वोपकरणं चाश्नीयात्।
नातिद्रुतम् अश्नीयात् अतिद्रुतं हि भुञ्जानस्योत्स्नेहनम् अवसादनं भोजनस्याप्रतिष्ठानं च भोज्यदोषसाद्गण्योपलब्धिश्च न नियता तस्मात् नातिद्रुतम् अश्नीयात् नातिविलम्बितम् अश्नीयात् अतिविलम्बितं हि भुञ्जानो न तृप्तिम् अधिगच्छति बहुभुङ्क्ते शीती भवति आहारजातं विषमं च पच्यते तस्मात् नातिविलम्बितम् अश्नीयात् अजल्पन् अहसन् तन्मना भुञ्जीत जल्पतो हसतोऽन्यमनसो वा भुञ्जानस्य त एव हि दोषा भवन्ति य एवाति द्रुतम् अश्नतः तस्मात् अजल्पन् अहसन् तन्मना भुञ्जीत आत्मानम् अभिसमीक्ष्य भुञ्जीत सम्यक् इदं ममोपशेते इदं नोपशेत इत्येवं विदितं हि अस्यात्मनः आत्मसात्म्यं भवति तस्मात् आत्मानम् अभिसमीक्ष्य भुञ्जीत सम्यक् इति भवति चात्र रसान् द्रव्याणि दोषांश्च विकारांश्च प्रभावतः वेदयो देशकालौ च शरीरं च सनोभिषक् तत्र श्लोकौ विमानार्थो रसद्रव्य दोषरोगा प्रभावतः द्रव्याणि नातिसेव्यानि त्रिविधं सात्म्यमेव च आहारायतनान्यष्टौ भोज्यसाद्गुण्यमेव च विमाने रससङ्ख्याते सर्वम् एतत् प्रकाशितम् इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते विमानस्थाने रसविमानं नाम प्रथमोऽध्यायः इति श्री धन्वन्तरिरर्पणमस्तु।